श्री इन्द्रकृतलक्ष्मीस्तोत्रम्। नमः कमलवासिन्यै नारायण्यै नमो नमः। कृष्णप्रियायै सततं महालक्ष्म्यै नमो नमः। पद्मपत्रेक्षणायै च पद्मास्यायै नमो नमः। पद्मासनायै पद्मिन्यै वैष्णव्यै च नमो नमः। सर्वसम्पत्स्वरूपिण्यै सर्वाराध्यै नमो नमः। हरिभक्तिप्रदात्र्यै च हर्षधात्र्यै नमो नमः। कृष्णवक्षस्थितायै च कृष्णेशायै नमो नमः। चन्द्रशोभास्वरूपायै रत्नपद्मे च शोभने सम्पत्यधिष्ठातृदेव्यै महादेव्यै नमो नमः। नमो वृद्धिस्वरूपायै वृद्धिदायै नमो नमः। वैकुण्ठे या महालक्ष्मी या लक्ष्मी क्षीरसागरे स्वर्गलक्ष्मी इन्द्रगेहे राज्यलक्ष्मी नृपालये गृहलक्ष्मीश्च गृहीणां गेहे च गृहदेवता सुरभिः सागरे जाता दक्षिणा यज्ञकामने अदितिर्देवमाता त्वं कमला कमलालये स्वाहा त्वं च हविर्धाने कव्यदाने स्वधा स्मृता त्वं हि विष्णुस्वरूपा च सर्वाधारा वसुन्धरा शुद्धसत्त्वस्वरूपा त्वं नारायणपरायणा क्रोधहिंसावर्जिता च वरदा शारदा शुभा परमार्थप्रदा त्वं च हरिदास्य प्रधापरा यया विना जगत्सर्वं भस्मीभूतमसारकं जीवन्मृतं च विश्वं च शश्वः सर्वं यया विना सर्वेषां च परामाता सर्वबान्धवरूपिणी धर्मार्थकाममोक्षाणां त्वं च कारणरूपिणी यथा माता स्तनान्धानां शिशूनां शैशवे सदा तथा त्वं सर्वदा माता सर्वेषां सर्वरूपतः मातृहीनस्तनान्धस्तु स च जीवति दैवतः त्वया हीनो जनः कोऽपि न जीवत्येव निश्चितं सुप्रसन्नस्वरूपा त्वं मां प्रसन्ना भवाम्बिके वैरिग्रस्तं च विषयं देहि मह्यं सनातनी अहं यावत्त्वया हीनबन्धुहीनश्च भिक्षुकः सर्वसम्पद्विहीनश्च तावदेव हरिप्रिये राज्यं देहि श्रियं देहि बलं देहि सुरेश्वरि कीर्तिं देहि धनं देहि यशो मह्यं च देहि वै कामं देहि मतिं देहि भोगान् देहि हरिप्रिये ज्ञानं देहि च धर्मं च सर्वसौभाग्यमीप्सितं प्रभावं च प्रतापं च सर्वाधिकारमेव च जयं पराक्रमं युद्धे परमैश्वर्यमेव च। इति श्री इन्द्रकृतलक्ष्मीस्तोत्रम्।